श्रीस्वर्णाकर्षणभैरवस्तोत्रं श्रीगणेशाय नमः श्रीमार्कण्डे उवाच भगवन्प्रमथाधीश शिवतुल्यपराक्रम पूर्वमुक्तस्त्वया मन्त्रं भैरवस्य महात्मनः इदानीं श्रोतुमिच्छामि तस्य स्तोत्रमनुत्तमं तत्केनोक्तं पुरा स्तोत्रं पठनात् तस्य किं फलम् तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे नन्दिकेश्वर श्रीनन्दिकेश्वर उवाच इदं महाभाग लोकानामुपकारक स्तोत्रं बटुकनाथस्य दुर्लभं भुवनत्रये सर्वपापप्रशमनं सर्वसम्पत्तिदायकम् दारिद्र्यशमनं पुंसा मापदाभयहारकम् अष्टैश्वर्यप्रदं नृणां पराजयविनाशनं महाकान्तिप्रदं चैव सोमसौन्दर्यदायकं महाकीर्तिप्रदं स्तोत्रं भैरवस्य महात्मनः न वक्तव्यं निराचारे हि पुत्राय च सर्वथा शुचये गुरुभक्ताय शुचयेऽपि तपस्विने महाभैरवभक्ताय सेविते निर्धनाय च निजभक्ताय वक्तव्यमन्यथा शापमाप्नुयात् स्तोत्रमेतद्भैरवस्य ब्रह्मा विष्णुशिवात्मनः शृणुष्वबृहितो ब्रह्मन् सर्वकामप्रदायकं विनियोगः ॐ अस्य स्तोत्रस्य ब्रह्मा ऋषिः छन्दः श्री भैरव देवता ह्रीं बीजं क्लीं शक्तिः सः कीलकं मम सर्वकामसिद्ध्यर्थे पाठे विनियोगः ध्यान मन्दारद्रुमूलभाजीविजेते रत्नासने संस्थिते दिव्यं चारुणचञ्चुकाधर ऋचा देव्याकृतालिङ्गनः भक्तेभ्याकरत्नपात्रभरितं स्वर्णददानो भृशं स्वर्णाकर्षणभैरवो भवतु मे स्वर्गापवर्गतप्रदाः स्तोत्रपाठ ॐ नमस्तेस्तु भैरवाय ब्रह्माविष्णुशिवात्मने नमः त्रैलोक्यवन्द्याय वरदाय परात्मने नरत्नसिंहासनस्थाय दिव्याभरणशोभिने नमस्ते अनेकहस्ताय अनेकशिरसे नमः नमस्ते अनेकनेत्राय अनेकविभवे नमः नमस्ते अनेककण्ठाय अनेकान्ताय ते नमः नमोस्त्वनेकैश्वर्याय अनेकदिव्यते जसे अनेकायुधयुक्ताय अनेकसुरसेविने अनेकगुणयुक्ताय महादेवाय ते नमः नमो दारिद्र्यकालाय महासम्पत्प्रदायिने श्रीभैरवीप्रयुक्ताय त्रिलोकेशाय ते नमः दिगम्बरनमस्तुभ्यं दिगीशाय नमो नमः नमोऽस्तु दैत्यकालाय पापकालाय ते नमः सर्वज्ञाय नमस्तुभ्यं नमस्ते दिव्यचक्षुषे अजिताय नमस्तुभ्यं जितामित्राय ते नमः नमस्ते रुद्रपुत्राय गणनाथाय ते नमः नमस्ते वीरवीराय महावीराय ते नमः नमोऽस्त्वनन्तवीर्याय महाघोराय ते नमः नमस्ते घोर घोराय विश्व विश्वघोराय ते नम नम उग्रा शाताय गुरवे गुरवका नम प्रणवरूपिने नमस्ते वागवाख्यामा नम नमस्ते कामराजाय योषित काम ते नम दीर्घ महामायापते नमः सृष्टिमायास्वरूपाय विसर्गाय सम्यायिने रुद्रलोकेशपूज्याय ह्यापदुद्धारणाय च नमो अजामलबद्धाय सुवर्णाकर्षणाय ते नमो नमो भैरवाय महादारिद्र्यनाशिने उन्मूलनकर्मठाय यलक्ष्म्या सर्वदा नमः नमो लोकत्रेशाय स्वानन्दनिहिताय ते नमः श्रीबीजरूपाय सर्वकामप्रदायिने नमो महाभैरवाय श्रीरूपाय नमो नमः धनाध्यक्षं नमस्तुभ्यं शरण्याय नमो नमः नमः प्रसन्नरूपाय ह्यादिदेवाय ते नमः नमस्ते मन्त्ररूपाय नमस्ते रत्नरूपिणे नमस्ते स्वर्णरूपाय सुवर्णाय नमो नमः नमः सुवर्णवर्णाय महापुण्याय ते नमः नमः शुद्धाय बुद्धाय नमः संसारतारिणे नमो देवाय गुह्याय प्रबलाय नमो नमः नमस्ते बलरूपाय बलनाशिने नमस्ते स्वर्गसंस्थाय नमो भूर्लोकवासिने नमः पातालवासाय निराधाराय ते नमः नमो नमः स्वतन्त्राय यनन्ताय नमो नमः द्विभुजाय नमस्तुभ्यं भुजत्रय सुशोभिने नमोऽमादिसिद्धाय स्वर्णहस्ताय ते नमः पूर्णचंद्र प्रतीकाश वदनाजशो भीने नमस्ते स्वर्ण स्वर्णाशोभिने नमस्वर्नाकर्षणय स्वर्णाभा नम नमस्ते स्वर्णक स्वर्नालारिणे स्वर्ण सिंहासनस्था स्वर्ण पा ते नम नमस्वर्णाभपारा स्वर्ण कांची सुशोभिने नमस्ते जंघाय भक्त काम दुघात्मने नमस्ते स्वर्ण भक्ता कलपरुक्षस्विने चिंतामणिस्वूपा नमो सेविने कलपद्रुम दसा बहुस्वर्ण प्रदाय भयकालाय भक्भ्य सर्वाभीष्ट प्रदिने नमो हेमाकर्षा भैरवाय नमो नम स्तवे अने संतुष्टोलोकेश भैरव पश्यम शरणागत वत्सल श्रीभैरवधनाध्यक्ष शरणं त्वां भजाम्यहं प्रसीद सकलान् कामान् प्रयच्छ मम सर्वदा फलश्रुतिश्रीमहाभैरवस्येदं स्तोत्रसूक्तं सुदुर्लभं मन्त्रात्मकं महापुण्यं सर्वैश्वर्यं प्रदायकं यः पठेन्नित्यमेकाग्रम् पातकैस विमुच्यते लभते लक्ष्मी वापनुयात चिंता चिंतामने मवाप्नोति धेनुम कल्पतरुम ध्रुवम स्वर्णराशे मवाप्नोति सिद्धिमेव समानवहा संध्यायैह पठे स्तोत्रम दशारुत्या नरोत्तमै स्वप्ने श्री भैरवस्तस्य साक्षात भूतो जगत गुरु स्वर्णराशे ददात्येव तत्क्षणान्नास्ति संशयः सर्वदा यः पठित्स्तोत्रं भैरवस्य महात्मनः लोकत्रयं वशीकुर्यात् अचलं श्रियं चाप्नुयात् न भयं लभते क्वापि विघ्नभूतादिसम्भवं म्रियन्ते शत्रवोऽवश्यं लक्ष्मीनाश्यमवाप्नुयात् अक्षयं लभते सौख्यं सर्वदा मानवोत्तमः अष्टचाश्ता नढ़्यों प्रकीर्तितः प्रकर्ति दारिद्र्युखशमन ययेन संजपे धीमान स्त्रोत्र प्रपठे सदा महाभैरव स्वांतकाले स्वातका भवध्रुव मूलमंत्र ऐं क्लां क्लीं क्लूं ह्रां ह्रीं ह्रूं सः वम् आपदुद्धारणाय अजामलबद्धाय लोकेश्वराय स्वर्णाकर्षणभैरवाय मम दारिद्र्यविद्वेषणाय श्रीं महाभैरवाय नमः इति श्रीस्वर्णाकर्षणभैरवस्तोत्रं सम्पूर्णं श्री श्रीभैरवार्पणमस्तु